ओम श्री शुक्र अष्टोत्तर शतनाम स्तोत्रम प्रारंभः। शुक्र शुचिः शुभगुण शुभदः शुभलक्षणः शोभनाक्षः शुभ्ररूपः शुद्धः स्फटिकभास्वरः दीनार्तिहारको दैत्य गुरुदेवाभिवन्दितः काव्यासक्तः कामपालः कविः कल्याणदायकः भद्रमूर्तिर्भद्रगुणो भार्गवो भक्तपालनः भोगदो भुवनाध्यक्षो भुक्तिमुक्तिफलप्रदः चारुशीलश्चारुरूपश्चारुचन्द्रनिभाननः निधिर्निखिल शास्त्रज्ञो नीति विद्याधुरन्धरः सर्वलक्षणसम्पन्नः सर्वावगुणवर्जितः समानाधिक निर्मुक्तः सकलागमपारगः भृगुर्भोगकरो भूमि सुरपालन तत्परः मनस्वी मानदो मान्यो मायातीतो महाशयः बलिप्रसन्नो भयदो बलि बलपराक्रमः भवपास परित्यागो बलिबन्ध विमोचकः घनाशयो घनाध्यक्षो कम्बुग्रीव कलाधरः कारुण्यरस संपूर्णः कल्याण गुणवर्धनः श्वेतांबर श्वेतवपुः चतुर्भुज समन्वितः अक्षमालाधरो चिन्त्य अक्षीण गुणभासुरः नक्षत्रगण संचारो नयदो नीतिमार्गदः वर्षप्रदो हृषीकेश क्लेशनाशकरः कविः चिन्तितार्थप्रदस्यान्तमतिश्चित्तसमाधिकृत् आधिव्याधिहरो भूरि विक्रमः पुण्यदायकः पुराणपुरुषः पूज्यः पुरुहूतादिसन्नुतः अजेयो विजितारातिर्विविधाभरणोज्ज्वलः कुन्दपुष्पप्रतीकाशो मन्दहासो महामतिः मुक्ताफलसमानाभो मुक्तिदो मुनिसन्नुतः रत्नसिंहासनारूढो रथस्थो रजतप्रभः सूर्यप्राग्देशसञ्चारः सुरशत्रु सुहृत्कविः तुलावृषभराशीशो दुर्धरो धर्मपालकः भाग्यदो भव्यचारित्रो भवपाशविमोचकः गौडदेशेश्वरो गुप्ता गुणी गुणविभूषणः ज्येष्ठा नक्षत्रसम्भूतो ज्येष्ठश्रेष्ठः शुचिस्मितः अपवर्गप्रदोऽनन्तः सन्तानफलदायकः सर्वैश्वर्यप्रदः सर्वगीर्वाणगणसन्नुतः। ఇది శ్రీ శుక్ర అష్టోత్తర శతనామ స్తోత్రం సంపూర్ణం।